महादेव शंभो। महाकालेश्वराय शिवाय नमः। भो बान्धवाः मित्राणि, अहम् उज्जयिन्याम् अस्मि। महाकाल सन्निकटे अस्मि। भवन्तः सर्वे पश्यन्तु। अति मनोरमं सुन्दरं च भव्यं च दृश्यं मन्दिरं। हर हर महादेव शंभो। हर हर महादेव शंभो। ओम नमः शिवाय शांताय कारणत्रय हेतवे निवेदयामि चात्मानं त्वं गतिः परमेश्वरः। हर हर महादेव शंभो। नमः पार्वतीपतये। नमः शिवाय। ओम नमः शिवाय।